नमस्ते प्रिय प्रेक्षकाः। अत्र श्रीमदा मेल्पत्तूर् नारायणभट्टपादेन विरचितात् श्रीमन्नारायणीयात् दक्षचरितमिति त्रयोविंशतितम दशकात् समुद्धृतः पञ्चमः श्लोकः अहमत्र पठामि। तं नारदस्तु सममङ्गिरसा दयालुः सम्प्राप्य तावदुपदर्श्य सुतस्य जीवं कस्यास्मि पुत्र इति तस्य गिरा विमोहं त्यक्त्वा त्वदर्चनविधौ। अथ श्लोकस्य पदच्छेदः। तं नारदः तु समम् अङ्गिरसा दयालुः सम्प्राप्य तावद् उपदर्श्य सुतस्य जीवं कस्य अस्मि पुत्रः इति तस्य गिरा विमोहं त्यक्त्वा त्वदर्चनविधौ नृपतिं न्ययुङ्क्त। अनन्तरम् अन्वयः। दयालुः नारदः तु अङ्गिरसा समं तं सम्प्राप्य सुतस्य जीवं तावद् उपदर्श्य कस्य पुत्रः अस्मि इति तस्य गिरा विमोहं त्यक्त्वा त्वदर्चनविधौ नृपतिं न्ययुङ्क्त। अन्ते श्लोकस्य सारांशश्च। दयार्द्रचेताः नारदऋषिः मायया मोहाच्छिदं चित्रकेतुराजानम् अङ्गिरसं महर्षिणा साकं सन्दृश्य मृतस्य अस्य पुत्रस्य जीवं योगबलेन उपदर्शयति स्म। अहं कस्य आत्मजः जीवात्मनः पितरौ नास्ति इति जीवस्य वचनं निशम्य मायान्मुक्तः सः चित्रकेतुः भवन्तमाराधितुम् आरभत इति श्लोकस्य सारांशः। धन्यवादः।